ఓం శ్రీ గురుభ్యో నమః. అవ్యన్ స్టార్ట్. श्री गुरुभ्यो नमः. श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः. संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः. इषुभिः श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजिष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन. क्लैब्यमात्मगम पार्थानैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं शक्तोत्तिष्ठ परन्तपः. गुरुना परन्तपा. अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदनः. इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदना. गुरुना हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्षमपि इह लोके हत्वा थकामांस्तु गुरून्यहैव भुञ्जीय भोगान् रुद्रप्रतिघ्रान् न चैतद्विद्म कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेम यानेव हत्वा न जिजीविषामः हे वस्थिता प्रमुखे धार्तराष्ट्राः. कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेतः. यच्छ्रेय स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्चोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नवृद्धं राज्यं सुराणामपि चाधिपत्यम्. संजय उवाच एवमुक्त्वा ऋषिकेशः गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः. श्रीभगवानुवाच तमुवाच ऋषिकेशः गुडा. See, you have told Sanjay Uvacha, na? Yes, ma'am. Then once again you tell that. Which ma'am? Sanjay Uvacha. एवम् उक्त्वा ऋषिकेशः गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूव. तमुवाच ऋषिकेशः गुडाकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः. श्रीभगवानुवाच शोचानन्वशोचस्त्व प्रज्ञावादांश्च भाष्यसे गतासूं च नानुशोचन्ति पंडिताः. नत्वेवाहं जातुनासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्. Very good. Okay.